ॐ प्रजापतिः प्रजा असृजता ता अस्मात् सृष्टाः पराचीरायन् तासागो रोहिणीमभ्यध्यायतो सोकामयता उपमावर्तेता समेनया गच्छेयेति स एतं प्रजापतये रोहिण्यै चुरुन्निरवपत् ततो वै सा तमुपावर्तत समेनया गच्छता उपहवाएनं प्रियमावर्तते सम्प्रियेण गच्छते य एतेन हविषा यजते यौचैन देवं वेद सोऽत्र जुहोति प्रजापतये स्वाहा रोहिण्यै स्वाहा रोचमानायै स्वाहा प्रजाभ्यः स्वाहेति सोमो वा अकामयता ओषधीनागो राज्यमभिजयेयमिति स एतगो सोमाय मृगशीरुषाय श्यामाकञ्चरुं पयसि निरवपत् ततो वै स ओषधीनागो राज्यमभ्यजयत् समानानागो हवै राज्यमभिजयति य एतेन हविषा यजते यौजैन देवं वेद सोऽत्र जुहोति सोमाय स्वाहा मृगशीरुषाय स्वाहा इन्वगाभ्यः स्वाहौषधीभ्यः स्वाहा राज्याय स्वाहाभिजित्यै स्वाहेति रुद्रो वा अकामयता पशुमान् स एतनो रुद्रायार्द्रायै प्रय्यङ्गवञ्चरुं पयसि निरवपत् ततो वै स पशुमानभवत् पशुमान् हवै भवति य एतेन हविषा यजते यौचैन देवं वेद सोऽत्र जुहोति रुद्राय स्वाहार्द्रायै स्वाहा पिन्वमानायै स्वाहा पशुभ्यः स्वाहेति वृक्षा वा यमलोमकासीत् सा कामयता ओषधीभिर्वनस्पतिभिः प्रजायेयेति सैतमदित्यै पुनर्वसुभ्याञ्जुरन्निरवपत् ततो वा इयमोषधीभिर्वनस्पतिभिः प्राजायत प्रजायते हवै प्रजया पशुभिः य एतेन हविषा यजते य उजैन देवं वेद सोऽत्र जुहोति अदित्यै स्वाहा पुनर्वसुभ्याम् स्वाहा भूत्यै स्वाहा प्रजात्यै स्वाहेति बृहस्पतिर्वा अकामयत ब्रह्मवर्चसी स्यामिति स एतं बृहस्पतये तिष्यायनैवारञ्चुरुं पयसि निरवपत् ततो वै स ब्रह्मवर्चस्य भवत् ब्रह्मवर्चसी हवै भवति य एतेन हविषा यजते यौचैन देवं वेद सोऽत्र जुहोति बृहस्पतये स्वाहा तिष्याय स्वाहा ब्रह्मवर्चसाय स्वाहेति देवासुराः संयत्ता आसन् ते देवाः सर्पेभ्य आश्रेषाभ्य आज्येकरम्भन्निरवपन् तानेताभिरेव देवताभिरुपानयन् एताभिर्हवै देवताभिर्विशन्तम् भ्रातृव्यमुपनयति य एतेन हविषा यजते यौजैन देवं वेद सोऽत्र जुहोति सर्पेभ्यः स्वाहा श्रेषाभ्यः स्वाहा दन्दशूकेभ्यः स्वाहेति पितरो वा अकामयन्त पितृलोकार्ध्यामेति स एतं पितृभ्यो मघाभ्यः पुरोडाशकोषट्कपालं निरवपन् ततो वै ते पितृलोक आर्ध्वन् पितृलोके हवा अर्ध्वोति य एतेन हविषा यजते यौजैन देवं वेद सोऽत्र जुहोति पितृभ्यः स्वाहा मघाभ्यः स्वाहा नघाभ्यः स्वाहा गदाभ्यः। स्वाहा रुन्धतेभ्यः स्वाहेति। अर्यमा वा अकामयता पशुमान् स्यामिति। स एतमर्यम्णे फल्गुनीभ्याम् चरुन्निरवपत्। ततो वै स पशुमानभवत्। पशुमान् ह वै भवति। य एतेन हविषा यजते। योजैन देवं वेद सोऽत्र जुहोति। अर्यम्णे स्वाहा फल्गुणेभ्यः स्वाहा पशुभ्यः स्वाहेति। भगो वा अकामयत भगे श्रेष्ठी देवानागस्यामिति। स एतं भगाय फल्गुणेभ्याम् चरुन्निरवपत्। ततो वै स भगे श्रेष्ठी देवानामभवत्। भगे ह वै श्रेष्ठी समानानां भवति। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। भगाय स्वाहा फल्गुणेभ्यः स्वाहा श्रेष्ठाय स्वाहेति। सविता वा अकामयत शृण्मे देवा दधीरन् सवितास्यामिति। स एतगो सवित्रे हस्ताय पुरोडाशं द्वादशकपालन्निरवपदाशूनां व्रीहीणाम्। ततो वै तस्मै श्रद्देवा अदधत सविता भवत्। श्रद्धा वा अस्मै मनुष्या दधते। सविता समानानां भवति। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। सवित्रे स्वाहा हस्ताय स्वाहा ददते स्वाहा पृणते स्वाहा प्रयच्छते स्वाहा प्रतिगृह्णते स्वाहेति। त्वष्टा वा अकामयत चित्रं प्रजां विन्देयेति। स एतं त्वष्टे चित्रायै पुरोडाशमष्टाकपालं निरवपत्। ततो वै स चित्रं प्रजामविन्दत। चित्रगो ह वै प्रजां विन्दते। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। त्वष्ट्रे स्वाहा चित्रायै स्वाहा चैत्राय स्वाहा प्रजायै स्वाहेति। वायुर्वा अकामयत कामचारमेषु लोकेष्वभिजयेयमिति। स एतद्वायवे निश्चायै वृष्टे दुग्धं वयो निरवपत्। ततो वै स कामचारमेषु लोकेष्वभ्यजयत्। कामचारको हवा एषु लोकेष्वभिजयति। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। वायवे स्वाहा निष्यायै स्वाहा कामचाराय स्वाहाभिजित्यै स्वाहेति। अथाग्नि वा अकामयेताम् श्रेष्ठं देवानामभिजये वेति। तावेतमिन्द्राग्निभ्यां विशाखाभ्यां पुरोडाशमेकादशकपालं निरवपताम्। ततो वै तौ श्रेष्ठं देवानामभ्यजयताम्। श्रेष्ठगो ह वै समानानामभिजयति। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। इन्द्राग्निभ्याः स्वाहा विशाखाभ्याः स्वाहा श्रेष्ठाय स्वाहाभिजित्यै स्वाहेति। अथैतत्पौर्णमास्याद्यन्निर्वपति। कामो वै पौर्णमासी काम आज्यम् कामेनैव कामको समर्थयति। क्षिप्रमेण कोसकाम उपनमति। येन कामेन यजते सोऽत्र जुहोति। पौर्णमास्यै स्वाहा कामाय स्वाहा गत्यै स्वाहेति। मित्रो वा अकामयत मित्रधेयमेषु लोकेष्वभिजयेयमिति। स एतं मित्रायानो राधेभ्यश्चरन्निरवपत्। ततो वै स मित्रधेयमेषु लोकेष्वभ्यजयत्। मित्रधेयगो ह वा एषु लोकेष्वभिजयति। य एतेन हविषा यजते। यौजेन देवं वेद सोऽत्र जुहोति। मित्राय स्वाहा नो राधेभ्यः स्वाहा मित्रधे। मित्रधेयाय स्वाहाभिजित्यै स्वाहेति। इन्द्रो वा अकामयत ज्येष्ठं देवानामभिजयेयमिति स एतमिन्द्राय ज्येष्ठायै पुरोडाशमेकादशकपालं निरवपन् महाव्रीहीणाम्। ततो वै स ज्येष्ठं देवानामभ्यजयत्। ज्येष्ठगो ह वै समानानामभिजयति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। इन्द्राय स्वाहा ज्येष्ठायै स्वाहा ज्येष्ठाय स्वाहाभिजित्यै स्वाहेति। प्रजापतिर्वा अकामयत मूलं प्रजां विन्देयेति स एतं प्रजापतये मूलाय चरन्निरवपत्। ततो वै स मूलं प्रजामविन्दत। मूलगो ह वै प्रजां विन्दते। य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति। प्रजापतये स्वाहा मूलाय स्वाहा प्रजायै स्वाहेति। आपो वा अकामयन्त समुद्रं काममभिजयेमेति ता एतमभ्योषाढाभ्यश्चरन्निरवपन्। ततो वै ताः समुद्रं काममभ्यजयन्। समुद्रगो ह वै काममभिजयति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। अभ्यः स्वाहा षाढाभ्यः स्वाहा समुद्राय स्वाहा कामाय स्वाहा अभिजित्यै स्वाहेति। विश्वे वै देवा अकामयन्त अनपजय्यं च येमेति त एतं विश्वेभ्यो देवेभ्यो षाढाभ्यश्चरन्निरवपन्। ततो वै तेन पजय्यमजयन्। अनपजय्यगो ह वै जयति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। विश्वेभ्यो देवेभ्यः स्वाहा षाढाभ्यः स्वाहा अनपजय्याय स्वाहा जित्यै स्वाहेति। ब्रह्म वा अकामयत ब्रह्मलोकमभिजयेयमिति तदेतं ब्रह्मणेऽभिजिते चरन्निरमपत्। ततो वै तद्ब्रह्मलोकमभ्यजयते। ब्रह्मलोकगो ह वा अभिजयति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। ब्रह्मणे स्वाहाभिजिते स्वाहा ब्रह्मलोकाय स्वाहाभिजित्यै स्वाहेति। विष्णुर्वा अकामयत पुण्यज्ञश्लोकगो शृण्वीया न मा पापी कीर्तिरागच्छेदिति स एतं विष्णवे श्रोणायै पुरोडाशन्त्रिकपालं निरवपत्। ततो वै स पुण्यज्ञश्लोकमशृणुत नैनं पापी कीर्तिरागच्छत्। पुण्यगो ह वै श्लोकगो शृणुते नैनं पापी कीर्तिरागच्छति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। विष्णवे स्वाहा श्रोणायै स्वाहा श्लोकाय स्वाहा श्रुताय स्वाहेति। वसवो वा अकामयन्त अग्रं देवतानां परियामेति त एतं वसुभ्यः श्रविष्ठाभ्यः पुरोडाशमष्टाकपालं निरवपन्। ततो वै तेऽग्रं देवतानां पर्यायन्। अग्रगो ह वै समानानां पर्येति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। वसुभ्यः स्वाहा श्रविष्ठाभ्यः स्वाहा अग्राय स्वाहा परीत्यै स्वाहेति। इन्द्रो वा अकामयत दृढो शिथिलस्यामिति स एतं वरुणाय शतभिजये भेषजेभ्यः पुरोडाशं दशकपालं निरवपत् कृष्णानां व्रीहीणाम्। ततो वै स दृढो शिथिलो भवत्। दृढो ह वा अशिथिलो भवति। य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति। वरुणाय स्वाहा शतभिषजे स्वाहा भेषजेभ्यः स्वाहेति। अजो वा एकपादकामयता तेजस्वी ब्रह्मवर्चसी स्यामिति स एतमजा एकपदे प्रोष्ठपदेभ्यश्चरुन्निरवपत् ततो वै स तेजस्वी ब्रह्मवर्चस्य भवत् तेजस्वी हवै ब्रह्मवर्चसी भवति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति अजायैकपदे स्वाहा प्रोष्ठपदेभ्यः स्वाहा तेजसे स्वाहा ब्रह्मवर्चसाय स्वाहेति अहिर्वै बुद्धियो कामयता इमां प्रतिष्ठां विन्देयेति स एतमहये बुद्धियाय प्रोष्ठपदेभ्यः पुरोडाशं भूमिकपालं निरवपत् ततो वै स इमां प्रतिष्ठामविन्दत इमागो हवै प्रतिष्ठां विन्दते य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति अहये बुद्धियाय स्वाहा प्रोष्ठपदेभ्यः स्वाहा प्रतिष्ठायै स्वाहेति पूषा वा अकामयता पशुमान् स्यामिति स एतं पूष्णे रेवत्यै चरुन्निरवपत् ततो वै स पशुमान् भवत् पशुमान् हवै भवति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति पूष्णे स्वाहा रेवत्यै स्वाहा पशुभ्यः स्वाहेति अश्विनौ वा अकामयेताम् श्रोत्रस्विनावबधिरौ स्यावेति तावेतमश्विभ्यामश्वविभ्याम् पुरोडाशं विकपालं निरवपताम् ततो वै तौ श्रोत्रस्विनावबधिरावभवताम् श्रोत्रस्वी हवा अबधिरो भवति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति अश्विभ्यागु स्वाहा अश्वयुभ्यागु स्वाहा श्रोत्राय स्वाहा श्रुत्यै स्वाहेति यमो वा अकामयता पितृणागो राज्यमभिजयेयमिति स एतं यमाय बभरणेभ्यश्चरन्निरवपत् ततो वै स पितृणागो राज्यमभ्यजयत् समानानागो हवै राज्यमभिजयति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति यमाय स्वाहा बभरणेभ्यः स्वाहा राज्याय स्वाहाभिजित्यै स्वाहेति अथैतदमावास्याय आज्यन्निर्वपति कामो वा अमावास्या काम आज्यम् कामेनैव कामको समर्थयति क्षिप्रमेण कोसकाम उपनमति येन कामेन यजते सोऽत्र जुहोति अमावास्यायै स्वाहा कामाय स्वाहा गत्यै स्वाहेति चन्द्रमा वा अकामयता अहोरात्रानर्थमासान् मासान् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगोसलोकतामाप्नुयामिति स एतं चन्द्रमसे प्रतिदृश्यायै पुरोडाशं पञ्चदशकपालं निरवपत् ततो वै सोऽहोरात्रानर्थमासान् मासान् ऋतून् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगोसलोकतामाप्नोत् अहोरात्रानर्थमासान् मासान् ऋतून् संवत्सरमाप्त्वा चन्द्रमसः सायुज्यगोसलोकतामाप्नोति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति चन्द्रमसे स्वाहा प्रतिदृश्यायै स्वाहा अहोरात्रेभ्यः स्वाहार्धमासेभ्यः स्वाहा मासेभ्यः स्वाहा ऋतुभ्यः स्वाहा संवत्सराय स्वाहेति अहोरात्रे वा अकामयेताम् अत्यहोरात्रे मुच्येमहि ननावहोरात्रे आप्नुयातामिति ते एतमहोरात्राभ्यां चरुन्निरवपताम् द्वयानां व्रीहीणां शुक्लानां च कृष्णानां च स्वात्योर्दुग्धे श्वेत। श्वेतायै च कृष्णायै च ततो वै ते अद्यहोरात्रे अमुच्येते नैने अहोरात्रे आप्नुताम् अतिहवा अहोरात्रे मुच्यते नैनमहोरात्रे आप्नुतः य एतेन हविषा यजते यौतेन देवं वेद सोऽत्र जुहोति अह्ने स्वाहा रात्रिः स्वाहा अतिमुच्ये स्वाहेति उषा वा अकामयत प्रियादित्यस्य सुभगा स्यामिति सैतमुषसे चरुन्निरवपत् ततो वै सा प्रियादित्यस्य सुभगा भवत् प्रियो ह वै समानानागो सुभगो भवति य एतेन हविषा यजते य उचैन देवं वेद सोऽत्र जुहोति उषसे स्वाहा व्युष्यै स्वाहा व्यूषुष्यै स्वाहा व्युच्छन्यै स्वाहा व्युष्टायै स्वाहेति अथैतस्मै नक्षत्राय चरन्निर्वपति यथा त्वं देवानामसि एवमहं मनुष्याणां भूयासमिति यथा हवा एतद्देवानाम् एवगो हवा एष मनुष्याणां भवति य एतेन हविषा यजते य उजेन देवं वेद सोऽत्र जुहोति नक्षत्राय स्वाहोदेश्यते स्वाहा उद्यते स्वाहोदिताय स्वाहा हरसे स्वाहा भरसे स्वाहा भ्राजसे स्वाहा तेजसे स्वाहा तपसे स्वाहा ब्रह्मवर्चसाय स्वाहेति सूर्यो वा अकामयत नक्षत्राणां प्रतिष्ठा स्यामिति स एतगो सूर्याय नक्षत्रेभ्यश्चरन्निरवपत् ततो वै स नक्षत्राणां प्रतिष्ठा भवत् प्रतिष्ठा वै समानानां भवति य एतेन हविषा यजते य उतेन देवं वेद सोऽत्र जुहोति सूर्याय स्वाहा नक्षत्रेभ्यः स्वाहा प्रतिष्ठायै स्वाहेति अथैतमदित्यै चरन्निर्वपति इयं वा अदितिः अस्यामेव प्रतिष्ठति सोऽत्र जुहोति अदित्यै स्वाहा प्रतिष्ठायै स्वाहेति अथैतं विष्णवे चरुन्निर्वपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति सोऽत्र जुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठायै स्वाहेति। ॐ तृतीयस्यामितो दिवि सोम आसीत् तङ्गायत्र्याहरत् तस्य पर्णमच्छिद्यत तत्पर्णो भवत् तत्पर्णस्य पर्णत्वं ब्रह्म वै पर्णः यत्पर्णशाखया वत्सानपाकरोति ब्रह्मणैवैनानपाकरोति गायत्रो वै पर्णः गायत्राः पशवः तस्मात् त्रीणि त्रीणि पर्णस्य पलाशानि त्रिपदा गायत्री यत्पर्णशाखया गाः प्रार्पयति स्वयैवैना देवतया प्रार्पयति यं कामयेता पशुः स्यादिति अपर्णान् तस्मै शुष्का ग्रामाहरेत् अपशुरेव भवति यं कामयेत पशुमान् स्यादिति बहुपर्णान् तस्मै बहुशाखामाहरेत् पशुमन्तमेवैनं करोति यत्प्राचीमाहरेत् देवलोकमभिजयेत् यदुदीचीं मनुष्यलोकम् प्राचीमुदीचीमाहरति उभयोर्लोकयोरभिजित्यै इषेत्वोर्जेत्वेत्याह इषमेवोर्जं यजमाने दधाति वायवस्थेत्याह वायुर्वा अन्तरिक्षस्याध्यक्षाः अन्तरिक्षदेवत्याः खलु वै पशवः वायव एवैनान् परिददाति प्रवाहेनानेतदा करोति। यदाह वायवस्थेत्युपायवस्थेत्याह यजमानायैव पशूनुपह्वयते देवो वः सविता प्रार्पयत्वित्याह प्रसूत्यै श्रेष्ठतमाय कर्मण इत्याह यज्ञो हि श्रेष्ठतमं कर्म तस्मादेवमाह आप्यायध्वमग्निया देव भागमित्याह वत्सेभ्यश्च वा एताः पुरा मनुष्येभ्यश्चाप्यायन्त देवेभ्य एवैना इन्द्रायाप्याययति ऊर्जस्वतीः पयस्वतीरित्याह ऊर्जनो हि वयः सम्भरन्ति प्रजापतिरणमेवा अयक्ष्मा इत्याह प्रजात्यै मावस्तेन ईशतमाघजगोस इत्याह उक्त्यै रुद्रस्य हेतिः परिवो वृणक्त्वित्याह रुद्रादेवैनास्त्रायते ध्रुवा अस्मिन् गोपतौ स्यात बह्वीरित्याह ध्रुवा एवास्मिन् बह्वीः करोति यजमानस्य पशून् पाहीत्याह पशूनां गोपीठाय तस्मात् सायं पशव उपसमावर्तन्ते अनधः सादयति गर्भाणां धृत्या अप्रपादाय तस्मात् गर्भाः प्रजानामप्रपादुकाः उपरेव निदधाति उपरेव हि सुवर्गो लोकः स्वर्गस्य लोकस्य समष्टि देवस्य त्वा सवितुः प्रसव इत्यश्वपरशुमादत्ते प्रसूति अश्विनोर्बाहुभ्यामित्याह अश्विनो हि देवानामध्वर्यो आस्ताम् पूष्णो हस्ताभ्यामित्याह यत्यै यो वा ओषधीः पर्वशो वेद नैनाः स हिनस्ति प्रजापतिर्वा ओषधीः पर्वशो वेद स एना न हिनस्ति अश्वपर्श्वा बर्हिरच्छैः प्राजापत्यो वा अश्वस्य योनित्वाय ओषधीनामहि गोसाई यज्ञस्य घोषदसीत्याह यजमान एव रयिं दधाति प्रत्युष्टगो रक्षः प्रत्युष्टातय इत्याह रक्षसामपहत्ये प्रेयमगाधिषणा बर्हिरच्छेत्याह विद्या वै धिषणा विद्यदेवेन रच्छैते मनुना कृता स्वधया विदष्टेत्याह मानवीः परशस्वधा कृता तावहन्ति कवयः पुरस्तादित्याह शुश्रुवागोऽसौ वै कवयः यज्ञः पुरस्ताद् मुखत एव यज्ञमारभते अथो यदेतदुक्त्वा यतः कुतश्चाहरति तत्प्राच्या एव दिशो भवति देवेभ्यो जुष्टमिह बर्हिरासद इत्याह बर्हिषः समृद्धि कर्मणो न पराधाय देवानां परिशोतमसीत्याह यद्वा इदं किञ्च तद्देवानां परिशोतम् अथो यथावस्यसे प्रतिप्रोत्स्याहेदं करिष्यामीति एवमेव तदध्वर्युर्देवेभ्यः प्रतिप्रोत्स्य बर्हिर्दाति आत्मनो हि गोसायि यावदस्तम्भान् परिदिशेत् यत्तेषामुच्छिग्विष्यात् अतितद्यज्ञस्य रेचयेत् एकग्स्तम्भं परिदिशेत् तगो सर्वं दायात् यज्ञस्यानतिरेकाय वर्षवृद्धमसीत्याह वर्षवृद्धा वा ओषधयः देवबर्हिरित्याह देवेभ्य एवैनत्करोति मात्मान्वङ्मातिर्यगित्याह हि गोसायि पर्वतेराध्यासमित्याहध्यै आच्छेत्ता देवारिषमित्याह नास्यात्मनो मीयते य एवं वेद देवबर्हिः शतवर्षं विरोहेत्याह प्रजा वै बर्हिः प्रजानां प्रजननाय सहस्रमनुषामि वयगोरुहेमेत्याह आशिषमेवैतामाशास्ते पृथिव्याः संवृतः पाहेत्याह प्रतिष्ठित्ति अयङ्गायङ्गान् मुष्टीन् लुनोति मिथुनत्वाय प्रजात्ये। सुसम्भृता त्वा संभरामीत्याह ब्रह्मणैवैनत्संभरति अदित्यैरास्नासीत्याह इयं वा अदितिः अस्या एवैनद्रास्नां करोति इन्द्राण्ये सन्नहनमित्याह इन्द्राणी वा अग्रे देवता नागो समनह्यता सार्धोद् अर्थे सन्नह्यते प्रजा वै बर्हिः प्रजानामपरावापाय तस्मात् स्नावसन्तताः प्रजा जायन्ते पूषा ते ग्रन्थिं ग्रथ्नात्वित्याह पुष्टिमेव यजमाने दधाति स देवास्थादित्याह हि गोसायि पश्चात् प्राञ्चमुपगोहति पश्चाद्वै प्राचीनगोरेतो धीयते पश्चादेवास्मै प्राचीनगोरेतो दधाति इन्द्रस्य त्वा बाहुभ्यामुद्यच्छ इत्याह इन्द्रियमेव यजमाने दधाति बृहस्पतेर्मूर्ध्ना हरामीत्याह ब्रह्म वै देवानां बृहस्पतिः ब्रह्मणैवैनद्धरति उर्वन्तरिक्षमन्विहेत्याह गत्ये देवङ्गममसेत्याह देवानेवैनद्गमयति अनधः साधयति गर्भाणां धृत्या अप्रवादाय तस्माद्गर्भाः प्रजानामप्रपादुकाः उपरि वनिदधाति उपरि वहि सुवर्गो लोकः स्वर्गस्य लोकस्य समष्टि पूर्वेत्युरित्वा बर्हिः करोति यज्ञमेवारभ्य गृहीत्वोपवसति प्रजापतिर्यज्ञमसृजत तस्योखे अस्रगुंसेताम् यज्ञो वै प्रजापतिः यत्सान्नायोखे भवतः यज्ञस्यैव तदुखे उपदधात्यप्रस्रगोसाय शुन्धध्वं देव्याय कर्मणे देवयज्ञाय इत्याह देवयज्ञाय एवैनानि शुन्धते मातरिश्वनो घर्मोऽसीत्याह अन्तरिक्षं वै मातरिश्वनो घर्मः येषां लोकानां विधृत्यै द्यौरसि पृथिव्यसीत्याह दिवश्च ह्येषा पृथिव्याश्च संभृता यदुखा तस्मादेवमाह विश्वधायासि परमेण धाम्नेत्याह पुष्टिर्वै विश्वधायाः वृष्टिमेवावरुन्धे द्रुगोहस्वमाः मारित्याह धृते वसूनां पवित्रमसीत्याह प्राणा वै वसवः तेषां वा एतद्भागधेयम् यत्पवित्रम् तेभ्य एवैनत्करोति शतधारको सहस्रधारमित्याह प्राणेष्वेवायुर्दधाति सर्वत्वाय त्रिवृत्पलाशशाखायान्दर्भमयं भवति त्रिवृत्वै प्राणः त्रिवृतमेव प्राणं मध्यतो यजमाने दधाति सौम्यः पर्णः स योनित्वाय साक्षात् पवित्रं दर्भाः प्राच्छायमधिनुदधाति तत्प्राणापानयो रूपम् तिर्यक् प्रातः तद्दर्शस्य रूपम् दार्श्यगृह्येतदः अन्नं वै चन्द्रमाः अन्नं प्राणाः उभयमेवोपैत्यजामित्राय तस्मादयगो सर्वतः पवते हुतस्तोको हुतो द्रप्स इत्याह प्रतिष्ठित्यै अयुषा स्कन्दाय न हि हुतग् स्वाहा कृतग् स्कन्दते दिविनाको नामाग्निः तस्य विप्रुषो भागधेयम् अग्नये बृहते नाकायेत्याह नाकमेवाग्निं भागधेयेन समर्थयति स्वाहाद्या वा पृथिवीभ्यामित्याह या वा पृथिव्योरेवैनत् प्रतिष्ठापयति पवित्रवत्यानयति अपां चैवोषधीनां जलसगोसगो सृजति अथो ओषधीष्वेव पशून् प्रतिष्ठापयति अन्वारभ्य वाचं यच्छति यज्ञस्य धृत्यै धारयन्नास्ते धारयन्त इव हि दुहन्ति। कामधुक्षैत्याह तृतीयस्यै त्रय इमे लोकाः इमानेव लोकान् यजमानो दुहे अमोमिति नाम गृह्णाति भद्रमेवासाङ्कर्माविष्करोति सा विश्वायुः सा विश्वव्यथा सा विश्वकर्मेत्याह इयं वै विश्वायुः अन्तरिक्षं विश्वव्यथाः असो विश्वकर्मा इमानेवैताभिर्लोकान् यथा पूर्वं दुहे अथो यथा प्रधात्रे पुण्यमाशास्ते एवमेवैना एतदुपस्तौति तस्मात् प्रागादित्युन्नीय वन्दमाना उपस्तुवन्तः पशून् दुहन्ति बहुदुग्धेन्द्राय देवेभ्यो हविर्दिवाचं विसृजते यथा देवतमेव प्रसूति दैव्यस्य च मानुषस्य च व्यावृत्यै तृणाः त्रिषत्या हि देवाः अवाजन्यमानन्वारभ्योत्तराः अपरिमितमेवावरुन्धे सदारुपात्रेण दुह्यात् अग्निवद्वैदारुपात्रम् यद्दारुपात्रेण दुह्यात् यातयाम्ना हविषा यजेत अथो खल्वाहुः पुरोडाशमुखानि वै हवेगोषि नेतैतः पुरोडाशको हविषो यामोऽस्तीति काममेव दारुपात्रेण दुह्यात् शूद्र एव न दुह्यात् असतो वा एष सम्भूतः यच्छूद्रः अहविरेव तदित्याहुः यच्छूद्रो दोग्धीति अग्निहोत्रमेव न दुह्यात् शूद्रः तद्धिनोत्पुनन्ति यदा खलु वै पवित्रमत्येति अथ तद्धविरिति सम्पृच्छ्यद्धमृतावधेरित्याह अपाञ्चैवोषधीनां च रसगोसगो सृजति तस्मादपाञ्चौषधीनां च रसमुपजीवामः मन्द्राधनस्य सातय इत्याह पुष्टिमेव यजमाने दधाति सोमेन त्वा तनस्मीन्द्राय दधीत्याह सोममेवैनत्करोति यो वै सोमं भक्षयित्वा संवत्सरगो सोमन्न पिबति पुनर्भक्ष्योऽस्य सोमपीठो भवति सोमः खलु वै सान्नाय्यम् एवं विद्वान् सान्नाय्यं पिबति अपुनर्भक्ष्योऽस्य सोमपीठो भवति न मर्मयेनापि दध्यात् यन्मर्मयेनापि दध्यात् पितृदेवत्यग्ः स्यात् अयस्पात्रेण वा दारुपात्रेण वापि दधाति तद्धि सदैवम् उदन्वद्भवति आपो वै रक्षोग्भिः रक्षसामपहत्यै अतस्तमसि विष्णवे त्वेत्याह यज्ञो वै विष्णुः यज्ञायैवै न तदस्तं करोति विष्णो हव्यगो रक्षस्वेत्याह गुप्त्यै अनर्हः साधयति गर्भाणां धृत्या अप्रपादाय तस्मात् गर्भाः प्रजानामप्रपादुकाः उपरि वनिदधाति उपरि वहि सुवर्गो लोकः सुवर्गस्य लोकस्य समष्टि कर्मणेवां देवेभ्यः शकेयमित्याह शक्यै यज्ञस्य वै सन्ततिमनुप्रजाः पशवो यजमानस्य सन्तायन्ते यज्ञस्य विच्छित्तिमनुप्रजाः पशवो यजमानस्य विच्छिद्यन्ते यज्ञस्य सन्ततिरसि यज्ञस्य त्वा सन्तत्यै शृणामि सन्तत्यै त्वा यज्ञस्येत्याह वनीयात् सन्तनोति यजमानस्य प्रजायै पशूनागो सन्तत्यै अपः प्रणयति श्रद्धा वा आपः श्रद्धामेवारभ्य प्रणीय प्रचरति अपः प्रणयति यज्ञो वा आपः यज्ञमेवारभ्य प्रणीय प्रचरति अपः प्रणयति वज्रो वा आपः वज्रमेव भ्रातृव्येभ्यः प्रहृत्य प्रणीय प्रचरति अपः प्रणयति आपो वै रक्षोग्भिः रक्षसामपहत्यै अपः प्रणयति आपो वै देवानां प्रियं धाम देवानामेव प्रियं धाम प्रणीय प्रचरति। अपः प्रणयति आपो वै सर्वा देवताः देवता एवारभ्य प्रणीय प्रचलति एषा यद्वेत्याः एषा यज्ञेन दादत्ते प्रत्युष्टगो रक्षः प्रत्युष्टा अरातय इत्याह रक्षसामपहत्ये धूरसेत्याह एष वैधुर्योऽग्निः तञ्जलमुपस्पृश्यादीयात् अध्वर्यं च यजमानं च प्रदहेत् उपस्पृश्यात्येति अध्वर्योश्च यजमानस्य च प्रदाहाय धूर्वदय्योऽस्मान् धूर्वति तन्धूर्वयं वयं धूर्वाम इत्याह द्वौ वाम पुरुषौ यञ्चैव धूर्वति यश्चैनं धूर्वति तावुभौ शुचार्पयति त्वं देवानामसि सस्नितमं वप्रितमं जुष्टतमं वह्नितमं देवहूतममित्याह यथा यजुरेवैततो अकृतमसि हविर्धानमित्याहानार्ति ध्रुवोऽस्वमाः पारित्याह धृते मित्रस्य त्वा चक्षुषा प्रेक्ष इत्याह मित्रत्वाय माभेर्मा संवित्था त्वा हिगोसि शमित्याह हिगोसाये यद्वै किञ्च वातो नाभिवाति तत्सर्वं वरुणदेवत्यम् उर्वातायेत्याह अवारुणमेवैनत् करोति देवस्य त्वा समितः प्रसव इत्याह प्रसूत्ये अश्विनोर्बाहुभ्यामित्याह अश्विनो हि देवानामध्वर्यो आस्ताम् उष्णो हस्ताभ्यामित्याह यत्ते अग्नये दुष्टं निर्वपामीत्याह अग्नय एवैनां दुष्टं निर्वपति त्र्यदुषा त्रय इमे लोकाः येषां लोकानामाप्ये तूष्णीं चतुर्थम् अपरिमितमेवावरुन्धे स एवमेवानुपूर्वगो हवेगोष निर्वपति इदं देवानामिदमुनः सहेत्याहं व्यावृत्ये स्वात्ये त्वा नारात्या इत्याह गुप्त्यै तमसेव मा एषोऽन्तश्चरति यः परीणहि सुवरभिविख्येशं वैश्वानरं ज्योतिरित्याह सुवरेवाभिविपश्यति वैश्वानरं ज्योतिः या वा पृथिवी हविषि गृहीत उत वेपेताम् द्रुहोहन्ताम् दुर्याद्या वा पृथिव्योरित्याह गृहाणाम् या वा पृथिव्योर्धृत्यै उर्वन्तरिक्षमन्विहेत्याह गत्यै अदित्यास्वोपस्थे साधयामीत्याह इयं वा अदितिः अस्यामेवैनदुपस्थे साधयति अग्ने हव्यगो रक्षस्वेत्याह इन्द्रो वृत्रमहन् सोपः अभ्यम्रियत तासां यज्ञयगो सदेवमासीत् तदपोदक्रामत् ते दर्भा अभवन् यद्दर्भैरपौत्पुनाति या एवमेध्या यज्ञयाः सदेवा आपः ताभिरेवैना उत्पुनाति द्वाभ्यामुत्पुनाति विराज्यदानः प्रतिष्ठित्यै श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। हरिः ओम्। गोविन्द हरि गोविन्द गोविन्द हरि गोविन्द। ॐ नमो नारायणाय।